श्री सूर्यवरद स्तोत्र ध्यानं सुरगणपित्रयक्ष सेवितं यसुरनिशाचर सिद्धवन्दितं वरकनकहुताशन प्रभं प्रणिपतितोऽस्मि हिताय भास्करं सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रजापतिः शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरेन्धरस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचर सिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं
पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्या मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि
रेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिहा
भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरेन्धरस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा
विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यैव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं
सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणः सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्ष्या मासा ऋतुस्तथा संवत्सरकरोऽश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने
नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः। धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः। कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः। कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा। संवत्सरकरोष्वत्थः कालचक्रो विभावसुः। पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः। लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः। वरुणः सागरोषुश्च जीमूतो जीवनोरिह। भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः। स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः। अनन्तः कपिलो भानुः कामदः सर्वतोमुखः। जयो विशालो वरदः सर्वधातुनिषेचिता। मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः। धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः। द्वादशात्मारविन्दाक्षः पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः। चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः। एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः। नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना। शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं। धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान्। सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं। वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं। सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान्। लभेत जातिस्मरतां सदा नरः। स्मृतिं च मेधां च स विन्दते पराम्। इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः। विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान्। शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः। क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं। धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने। नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते। सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः। पृथिव्यापश्च तेजश्च खं वायुश्च परायणः। सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च। इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः। ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः। वैद्युतो जाठरश्चाग्निरेन्धनस्तेजसां पतिः।
धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरेन्धरस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिह भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः
स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान् शृणुस्वावहितो राजन् शुचिर्भूत्वा समाहितः क्षणं च कुरु राजेन्द्र गुह्यं वक्ष्यामि ते हितं धौम्येन तु यथा प्रोक्तं पार्थाय सुमहात्मने नाम्नामष्टोत्तरं पुण्यं शतं तच्छृणु भूपते सूर्योर्यमा भगवस्त्वष्टा पूषार्कः सविता रविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधोऽङ्गारक एव च इन्द्रो विवस्वान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्नि रेन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वामराश्रयः कलाकाष्ठा मुहूर्ताश्च पक्षा मासा ऋतुस्तथा संवत्सरकरोष्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः लोकाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिरलोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतु आदिदेवोदितिः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा
मैत्रेण वपुषान्वितः एतद्वै कीर्तनीयस्य सूर्यस्येव महात्मनः नाम्नामष्टशतं पुण्यं शक्रेणोक्तं महात्मना शक्राच्च नारदः प्राप्तो धौम्यश्च तदनन्तरं धौम्याद्युष्टिरः प्राप्य सर्वान् कामान् वाप्तवान् सुरपितृगणयक्षसेवितं यसुरनिशाचरसिद्धवन्दितं वरकनकहुताशनप्रभं त्वमपि मनस्यभिदेहि भास्करं सूर्योदये यस्तु समाहितः पठेत् स पुत्रलाभं धनरत्नसञ्चयान् लभेत जातिस्मरतां सदा नरः स्मृतिं च मेधां च स विन्दते पराम् इममस्तवं देववरस्य यो नरः प्रकीर्तयेच्छुचिसुमनः समाहितः विमुच्यते शोकदवाग्निसागरा लभेत् कामान् मनसा यथेप्सितान्